गुरुध्यानम् गुरुध्यानम् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः तस्मै श्रीगुरवे नमः श्रीनिवासध्यानम् श्रीनिवासध्यानम् कल्किनन्तुरगारूढम् कल्किनन्तुरगारूढम् कलिकल्मषनाशनम् कलिकल्मषनाशनम् कल्याणदं कलिघ्नञ्च कल्याणदं कलिघ्नञ्च श्रीनिवासं भजे निशम् श्रीनिवासं भजे निशम् लक्ष्मीध्यानम् लक्ष्मीध्यानम् सर्वज्ञे सर्ववरदे सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते महालक्ष्मी नमोऽस्तु ते अथ संकल्पः अथ संकल्पः श्रीमदादिवराहक्षेत्रे श्रीमदादिवराहक्षेत्रे विराजमानस्य विराजमानस्य देवदेवात्मकस्य देवदेवात्मकस्य जगद्रक्षणार्थं जगद्रक्षणार्थं अवतीर्णस्य अवतीर्णस्य श्रीमदखिलाण्डकोटि श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य ब्रह्माण्डनायकस्य श्रीवेङ्कटेश्वरस्वामिनः श्रीवेङ्कटेश्वरस्वामिनः अनुग्रहप्रसादेन अनुग्रहप्रसादेन सर्वेषां सर्वेषां भक्तजनानां भक्तजनानां आधिव्याधि आधिव्याधि निवृत्तिद्वारा निवृत्तिद्वारा आयुरारोग्य आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम् ऐश्वर्याभिवृद्ध्यर्थम् विशूचिका विशूचिका कृमिजनित कृमिजनित समस्त समस्त दुष्प्रभाव दुष्प्रभाव निवारणार्थम् निवारणार्थम् सर्वारिष्ट सर्वारिष्ट निवृत्तिद्वारा निवृत्तिद्वारा सकल श्रेयः सकल श्रेयः अभिवृद्ध्यर्थम् अभिवृद्ध्यर्थम् राजद्वारे राजद्वारे राजमुखे राजमुखे सर्वदा सर्वदा दिग्विजय सिद्ध्यर्थम् दिग्विजय सिद्ध्यर्थम् अस्मिन् देशे अस्मिन् देशे शीघ्रमेव शीघ्रमेव पापीकूप पापीकूप पताकादि पताकादि परिपूरक परिपूरक सुवृष्टिप्राप्तिद्वारा सुवृष्टिप्राप्तिद्वारा सर्वसस्य सर्वसस्य अभिवृद्ध्यर्थम् अभिवृद्ध्यर्थम् गोधन गोधन अभिवृद्ध्यर्थम् अभिवृद्ध्यर्थम् समस्त समस्त पापक्षयार्थञ्च पापक्षयार्थञ्च श्रीमन्महाभारत श्रीमन्महाभारत अन्तर्गते अन्तर्गते विराटपर्वणि विराटपर्वणि यथाशक्ति यथाशक्ति त्रिंशाध्याय त्रिंशाध्याय अन्तर्गत अन्तर्गत श्लोकपारायणम् श्लोकपारायणम् श्रीशिवस्तोत्र श्रीशिवस्तोत्र पारायणञ्च पारायणञ्च आचार्यमुखेन आचार्यमुखेन करिष्यामहे करिष्यामहे श्रीकृष्णध्यानम् श्रीकृष्णध्यानम् कुटिलालकसंयुक्तम् कुटिलालकसंयुक्तम् पूर्णचन्द्रनिभाननम् पूर्णचन्द्रनिभाननम् विलसत्कुण्डलधरम् विलसत्कुण्डलधरम् कृष्णं वन्दे जगद्गुरुम् कृष्णं वन्दे जगद्गुरुम् देवीध्यानम् देवीध्यानम् या देवी सर्वभूतेषु या देवी सर्व भूतेषु कान्तिरूपेण संस्थिता कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः व्यासध्यानम् व्यासध्यानम् व्यासाय विष्णुरूपाय व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः वासिष्ठाय नमो नमः तेयान्तु तेयान्तु
यान्तु सहितास्तत्र सहितास्तत्र विराट नगरं प्रति गवाम शतसहस्राणि श्रीमंती गुणवंती च वयमपि वयमपि अनुगृह्णीमो द्विधा कृत्वा वरूधिनि वैशंपायन उवाच तेस्मगत्वा यथोद्दिष्टा दिशं वन्हेः महीपते सन्नत्था रथिनः सर्वे सपदाता बलोत्कटाः प्रतिवैरं चिकीर्षन्तो गोषु गृद्धा महाबलाः आदातुङ्गाः सुशर्माथा कृष्णपक्षस्य सप्तमीं अपरे दिवसे सर्वे राजन् सम्भूय कौरवाः अष्टम्यां ते गृह्णन्त गोकुलानि सहस्रशः इति श्रीमन्महाभारते विराटपर्वणि त्रिंशोऽध्यायः अथ श्रीशिवस्तोत्रम् श्रीकृष्ण उवाच नमोऽस्तुते शाश्वतसर्वयोने ब्रह्माधिपं त्वाम् ऋषयो वदन्ति तपश्च सत्त्वञ्च रजस्तमश्च त्वामेव सत्यञ्च वदन्ति सन्तः त्वं वै ब्रह्मा च रुद्रश्च वरुणोऽग्निः मनुर्भवः धाता त्वष्ट विधाता च त्वं प्रभुः सर्वतोमुखः त्वत्तो जातानि भूतानि स्थावराणि चराणि च त्वया सृष्टम् इदं कृत्स्नं त्रैलोक्यं सचराचरम् यानीन्द्रियाणीह मनश्च कृत्स्नम् येवायवः सप्त तथैव चाग्नयः ये देव संस्थाः तव देवताश्च तस्मात् परं त्वाम् ऋषयो वदन्ति वेदाश्च यज्ञाः सोमश्च दक्षिणा पावको हविः यज्ञोपगञ्च यत्किञ्चित् भगवान् तदसंशयम् इष्टं दत्तम् अधीतं च व्रतानि नियमाश्च ये ह्रीः कीर्तिः श्रीर्द्युतिः तुष्टिः सिद्धिश्चैव तदर्पणी कामः क्रोधः भयं लोभः मदस्तम्भः अधमत्सरः आधयः व्याधयश्चैव भगवन् तनवस्तव कृतिर्विकारः
प्रणयः प्रणयः प्रधानम् प्रधानम् बीजमव्ययम् बीजमव्ययम् मनसः मनसः परमायोनिः परमायोनिः प्रभावश्चापि प्रभावश्चापि शाश्वतः शाश्वतः अव्यक्तः अव्यक्तः पावनोचिन्त्यः पावनोचिन्त्यः सहस्रांशुः सहस्रांशुः हिरण्मयः हिरण्मयः आदिर्गणानाम् आदिर्गणानाम् सर्वेषाम् सर्वेषाम् भवान् वै भवान् वै जीविताश्रयः जीविताश्रयः महानात्मा महानात्मा मतिर्ब्रह्मा मतिर्ब्रह्मा विश्वशम्भुः विश्वशम्भुः स्वयंभुवः स्वयंभुवः बुद्धिः बुद्धिः प्रज्ञोपलब्धिश्च प्रज्ञोपलब्धिश्च संविख्यातिः संविख्यातिः भृतिस्मृतिः भृतिस्मृतिः पर्यायवाचकैः पर्यायवाचकैः शब्दैः शब्दैः महानात्मा महानात्मा विभाव्यते विभाव्यते त्वां बुद्ध्वा त्वां बुद्ध्वा ब्राह्मणो वेदात् ब्राह्मणो वेदात् प्रेमोऽहम् प्रेमोऽहम् विनियच्छति विनियच्छति हृदयम् हृदयम् सर्वभूतानां सर्वभूतानां क्षेत्रज्ञस्त्वं क्षेत्रज्ञस्त्वं ऋषिस्तुतः ऋषिस्तुतः सर्वतः सर्वतः पाणिपादस्त्वं पाणिपादस्त्वं सर्वतोक्षि सर्वतोक्षि शिरोमुखः शिरोमुखः सर्वतः सर्वतः श्रुतिमाल्लोके श्रुतिमाल्लोके सर्वमावृत्य सर्वमावृत्य तिष्ठसि तिष्ठसि फलं त्वमसि फलं त्वमसि तिग्मांशोः तिग्मांशोः निमेषादिषु निमेषादिषु कर्मसु कर्मसु त्वं वै प्रभार्चिः प्रभार्चिः पुरुषः पुरुषः सर्वस्य सर्वस्य हृदि संश्रितः हृदि संश्रितः अणिमा अणिमा महिमा महिमा प्राप्तिः प्राप्तिः ईशानः ईशानः ज्योतिरव्ययः ज्योतिरव्ययः त्वयि बुद्धिः त्वयि बुद्धिः मतिर्लोकाः मतिर्लोकाः प्रपन्नाः प्रपन्नाः संश्रिताश्च ये संश्रिताश्च ये ध्यानिनः ध्यानिनः नित्ययोगाश्च नित्ययोगाश्च सत्यसत्त्वा सत्यसत्त्वा वेदयते गुहाशयम् वेदयते गुहाशयम् प्रभुं पुराणम् प्रभुं पुराणम् पुरुषं च विग्रहम् पुरुषं च विग्रहम् हिरण्मयम् हिरण्मयम् बुद्धिमतां परांगतिं बुद्धिमतां परांगतिं सबुद्धिमान् सबुद्धिमान् बुद्धिमतीत्य तिष्ठति बुद्धिमतीत्य तिष्ठति विदित्वा विदित्वा सप्तसूक्ष्माणि सप्तसूक्ष्माणि षडङ्गं त्वाञ्च षडङ्गं त्वाञ्च मूर्तितः मूर्तितः प्रधान प्रधान विधियोगस्थः विधियोगस्थः त्वामेव त्वामेव विशते बुधः विशते बुधः इति इति श्रीमन्महाभारते श्रीमन्महाभारते अनुशासनपर्वणि अनुशासनपर्वणि श्रीशिवस्तोत्रम् श्रीशिवस्तोत्रम् सम्पूर्णं सम्पूर्णम् अथ नवग्रह प्रार्थना अथ नवग्रह प्रार्थना आदित्याय च सोमाय मंगलाय बुधाय च आदित्याय च सोमाय मंगलाय बुधाय च गुरु शुक्र शनिभ्यश्च राहवे केतवे नमः गुरु शुक्र शनिभ्यश्च राहवे केतवे नमः अथ क्षमा प्रार्थना अथ क्षमा प्रार्थना यदक्षर पद भ्रष्टम् यदक्षर पद भ्रष्टम् मात्राहि तत्सर्वं क्षम्यतां देव तत्सर्वं क्षम्यतां देव नारायण नमोस्तुते नारायण नमोस्तुते अथ भगवत् समर्पणम् अथ भगवत् समर्पणम् कायेन वाचा मनसेन्द्रियैर्वा कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् बुद्ध्यात्मना
भावा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि अथ लोकक्षेम प्रार्थना स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्याय्येन मार्गेण महीं महिषाः गो ब्राह्मणेभ्यः शुभमस्तु नित्यम् लोकाः समस्ताः सुखिनो भवन्तु अथ मङ्गलम् श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् श्रीनिवासाय मङ्गलम्।